भूतैर्महद्भिर्यैमाः पुरो विभुः निर्माय शेते यदमीषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृषीष्ट भगवान् वचांसि मे। भागवते श्रीशुकः स्ववचसां साहित्यशास्त्र प्रसिद्धालंकार प्रदत्वेन देहान्तर्गतं सर्वेन्द्रिय प्रेरकं श्रीहरिं प्रार्थयते। यः अयं विभुः विष्णुः महद्भिः पंचभूतैः पृथिव्यादिभिः सर्वाः इमाः पुरः अस्माकं शरीराणि निर्माति। अपि च अमूष्वेव पूर्षु सः भगवान् संशेते। अतएव अयं पुरुष इत्यपि शास्त्रे समभ्यधायि। पुरी शयन कारणेन भगवान् अयमेव षोडशात्मा अपि देहे वरिव्रतीति। पंचकर्मेन्द्रियाणि पंचज्ञानेन्द्रियाणि मनः अंतरिन्द्रियम् पंचभूतानि इति षोडश पदार्थाः तेष्वयं व्याप्य वर्तते। अथवा पंच कर्मेन्द्रियाणि पंच ज्ञानेन्द्रियाणि मनस्तु पंचरूपं मनो बुद्धिः अहंकारः चित्तं चेतना इति पंचदश पदार्थाः। एकश्च साक्षी षोडश संख्याकः। एवं षोडश पदार्थेषु अयं व्याप्य षोडश रूपः इति शास्त्रे कथ्यते। अपि च षोडश संख्याकान् गुणान् शब्द स्पर्श रूप रस गंध प्रभृतीन् ज्ञानेन्द्रियैः अनुभूयमानान् गुणान् अयमेव भुङ्क्ते। अपि च वाक् पाणि पाद पायूपस्थाख्यैः कर्मेन्द्रियैः अनुभूयमानान् आलाप कर्म गमन विसर्जन आनन्दाख्यान् पंचगुणानपि अयमेव भगवान् अयमेव परमात्मा बोभुजीति। अन्यच्च कार्यम् अनेनैव पुरुषेण क्रियमाणं मनोबुद्धि अहंकार चित्त चेतनाख्यैः मनसः प्रभेदैः यत्क्रियते संकल्प विकल्पाध्यवसाय अहंकार अल्पकाल स्मरण बहुकाल स्मरण रूपाणि कार्याणि अयमेव पुरुषः शरीरान्तः स्थित्वा निर्वर्तयति। साक्षी रूपः यः आत्मा जीवात्मा तस्मिन्नपि अयमेव अंतर्यामी रूपेण स्थित्वा सर्वेषां सुखदुःखानां ज्ञानानां च अनुव्यवसायं कारयति। सः विष्णुः मे वचांसि अलङ्कृषीष्ट। साहित्यशास्त्र प्रसिद्ध अलङ्कारयुक्तानि मम वचांसि करोतु सः भगवान् इति सम्प्रार्थये अहम्। तादृशान्येव हि वचांसि श्रोतॄणाम् आह्लादं जनयन्ति। अतः येन भगवता हयग्रीवरूपिणा वाचिस्थितेन पुंरूपेण
स्त्रीरूपेण वा तानि वचांसि अलङ्क्रियन्ते तासु वचस्सु अपूर्वः कोऽपि अर्थः तस्यैव अनुग्रहेण सम्पूर्यते तमिमं च अर्थं भगवानपि श्रुत्वा सम्प्रीयते भगवति च प्रीते सर्वेपि श्रोतारः अपि तानि इमानि वचांसि श्रुत्वा सम्प्रीयन्ते यद्यपि मम शरीरे स्थित्वा अयमेव परमात्मा वाचः विविधशास्त्रविषयाः प्रयुङ्क्ते तस्यैतस्य भगवतः अहं तु केवलम् अधिष्ठानम् तदेव उत्तरश्लोके वदति श्रीशुकः नमस्तस्मै भगवते वासुदेवाय वेधसे पपुर्ज्ञानमयं सौम्याः यन्मुखाम्बुरुहासवम् इति अयं वेदाः भगवान् स्वमुखकमलेन निःसृतं ज्ञानाख्यं मधु उद्धवार्जुन युधिष्ठिरादीन् पाययामास तस्मै भगवते मम नमांसि अत्र श्लोके वाक् इति यः शब्दः प्रयुक्तः तस्य वेदादिशास्त्रविषयाः वाचः इति अर्थस्तु वर्तते एव तथापि तासां सर्वासां वाणीनाम् अभिमानिनी लक्ष्मीदेवी अत्र वागिति संवर्ण्यते इति अहं भावयामि तामेव वाणीं भगवान् अलङ्करोतु इति श्रीशुकस्य प्रार्थना अत्र वर्तते भर्ता नाम परं नार्याः भूषणं भूषणैर्विना इति महाभारते नार्याः पत्न्याः भर्ता एव सर्वेभ्यः अपि भूषणेभ्यः अलङ्कारपदार्थेभ्यः अत्यन्तं श्रेष्ठः अलङ्कारभूतः अतः लक्ष्म्याः तत्पतिः नारायणः अयं हयग्रीवाख्यः एव अत्यन्तं मनोज्ञतमः अलङ्कारः अतः सः यदा लक्ष्मीम् अलङ्करोति लक्ष्मीस्वरूपम् अलङ्करोति तदैव लक्ष्म्या अभिमन्यमानानि सर्वेषामपि प्रवक्तॄणां वचांसि अलङ्कृतानि भवन्ति लक्ष्म्या च नारायणसहितया अनुगृहीतानि एतानि वचांसि सर्वानपि ब्रह्मादीन् मानुषान्तान् श्रोतॄन् प्रभावयन्ति आह्लादयन्ति च एवं रूपेण लक्ष्मी हयग्रीवयोः स्तोत्रमिदं श्रीशुकेन कृतमिति व्याख्याति मे मतिः।